शिवो महेश्वरः शम्भु पिनाकी शशिशेखरा वामदेवो विरूपाक्ष कपर्दी नीललोहिता शङ्करः शूलपाणिश्च खड्वाङ्गी विष्णुवल्लभा शिपिविष्टोऽम्बिकानाथ श्रीकण्ठो भक्तवत्सला भवः सर्वस्त्रिलोकेश शितिकण्ठः शिवा प्रिया उग्रकपाली कामारी रन्धकासुरसूदना गङ्गाधरो ललाटाक्ष कालकालकृपानिधि भीमपरशुहस्तश्च मृगपाणी जटाधरा कैलासवासी कवची कठोरस्त्रिपुरान्तका वृषाङ्को वृषभारूढो भस्मो धूलितविग्रहा सामप्रियस्वरमय स्त्रयीमूर्तिरनीश्वरा सर्वज्ञ परमात्मा च सोमसूर्याग्निलोचना हविर्यज्ञमयः सोम पञ्चवक्त्रः सदाशिवा विश्वेश्वरो वीरभद्रो गणनाथ प्रजापति हिरण्यरेता दुर्दर्शो गिरीशो गिरीशो नघ भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रिया कृत्तिवासा पुराराति भगवान् प्रमथाधिप मृत्युञ्जयः सूक्ष्मतनु जगद्व्यापी जगद्गुरु व्योमकेशो महासेन जनकश्चारुविक्रमा रुद्रो भूतपतिस्थाणु रहिर्भुज्ञो दिगम्बरा अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहा शाश्वतखण्डपरसुरजः पाशविमोचका मृडपशुपतिर्देवो महादेवो व्ययो हरि पूषदन्तभिदव्यग्रो दक्षाद्वरहरोहरा भगनेत्रभिदव्यक्त सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्त स्थारकः परमेश्वरः। एवं श्रीशम्भुदेवस्य नाम्नामष्टोत्तरशतं सम्पूर्णम्।